नमो भगवते वासुदेवाय। अथ 82तमोऽध्यायः। श्रीशुक उवाच। अथैकदा द्वारवत्यां वसतो रामकृष्णयोः सूर्योपरागः सुमहानासीत् कल्पक्षये यथा। तं ज्ञात्वा मनुजा राजन् पुरस्तादेव सर्वतः समन्तपञ्चकं क्षेत्रं ययुः श्रेयो विधित्सया। निःक्षत्रियां महीं कुर्वन् रामः शस्त्रभृतां वरः। नृपाणां रुधिरौघेण यत्र चक्रे महाह्रदान् ईजे च भगवान् रामो यत्रास्पृष्टोऽपि कर्मणा। लोकस्य ग्राहयन्नीशो यथान्योघापनुत्तये महत्यां तीर्थयात्रायां तत्रागन् भारतीः प्रजाः। वृष्णयश्च तथा क्रूर वसुदेवाहुकादयः। ययुर्भारत तत्क्षेत्रं स्वमघं क्षपैष्णवः। गदप्रद्युम्नसाम्बाद्याः सुचन्द्रसुकसारणैः आस्ते निरुद्धो रक्षायां कृतवर्मा च यूथपः। ते रथैर्देवधिष्ण्याभैर्हयैश्च तरलप्लवैः गजैर्नदद्भिरभ्राभैर्निर्भिर्विद्याधरद्युभिः व्यरोचन्त महातेजाः पथि काञ्चनमालिनः। दिव्यस्रग्वस्त्रसन्नाहाः कलत्रैः खेचरा इव। तत्र स्नात्वा महाभागा उपोष्य सुसमाहिताः। ब्राह्मणेभ्यो ददुर्धेनुर्वासहस्रगरुक्ममालिनीः। रामहृदेषु विधिवत् पुनराप्लुत्य वृष्णयः। ददुः स्वन्नं द्विजाग्रेभ्यः कृष्णेनो भक्तिरस्त्विति। स्वयं च तदनुज्ञाता वृष्णयः कृष्णदेवताः। भुक्तोपविविशुः कामं स्निग्धच्छायाङ्घ्रिपाङ्घ्रिषु। तत्रागतांस्ते ददृशुः सुहृत्सम्बन्धिनो नृपान्। मत्स्योऽसि नरकौसल्य विदर्भकुरुसृञ्जयान्। काम्बोजकैकयान् मद्रान् कुन्तीनानर्तकेरलान्। अन्यांश्चैवात्मपक्षीयान् परांश्च शतशो नृप। नन्दादीन् सुहृदो गोपान् गोपीश्चोत्कण्ठिताश्चिरम्। अन्योन्यसन्दर्शनहर्षरंहसा प्रोत्फुल्लहृद्वक्त्रसरोरुहश्रियः। आश्लिष्य गाढं नयनैः स्रवज्जला हृष्यत्वचोरुद्धगिरो ययुर्मुदम्। स्त्रियश्च संवीक्ष्य मिथोतिसौहृद स्मितामलापाङ्गदृशोभिरेभिरे। स्तनैः स्तनान् कुङ्कुमपङ्करुषितान् निहत्य दोर्भिः प्रणयाश्रुलोचनाः। ततोऽभिवाद्य ते वृद्धान् यविष्ठैरभिवादिताः। स्वागतं कुशलं पृष्ट्वा चक्रुः कृष्णकथामिथः। पृथा भ्रातॄन् स्वश्रीर्वीक्ष्य तत्पुत्रान् पितरावपि। भ्रातृपत्नीर्मुकुन्दं च जहौ संकथया शुचः। कुन्त्युवाच आर्यभ्रातरहं मन्ये आत्मानमकृताशिषं। यद्वा आपत्सु मद्वार्तां नानुस्मरथ सत्तमाः। सुहृदो ज्ञातयः पुत्रा भ्रातरः पितरावपि। नानुस्मरन्ति स्वजनं यस्य दैवमदक्षिणं।
वसुदेव उवाच अम्बमास्मानसूयेथा दैवक्रीडनकान्नरान् ईशस्य हि वशे लोकः कुरुते कार्यतेऽथ वा कंसप्रतापिताः सर्वे वयं याता दिशं दिशम् एतर्हेव पुनः स्थानं दैवेनासादिताः स्वसः। श्रीशुक उवाच वसुदेवोग्रसेनाद्यैर्यदुभिस्तेऽर्चिता नृपाः आसन्नच्युतसन्दर्श परमानन्दनिर्वृताः भीष्मो द्रोणोऽम्बिकापुत्रो गान्धारी ससुता तथा सदाराः पाण्डवाः कुन्ती सृञ्जयो विदुरः कृपः कुन्तीभोजो विराटश्च भीष्मको नग्नजिन्महान् पुरुजिद्द्रुपदः शल्यो धृष्टकेतुः सकाशिराट् दमघोषो विशालाक्ष्यो मैथिलो मद्रकेकयौ युधामन्युः सुशर्मा च ससुता बाह्लिकादयः राजानो ये च राजेन्द्र युधिष्ठिरमनुव्रताः श्रीनिकेतं वपुः सौरेः सस्त्रीकं वीक्ष्य विस्मिताः अथ ते रामकृष्णाभ्यां सम्यक् प्राप्तसमर्हणाः प्रशशंसुर्मुदा युक्ता वृष्णीन् कृष्णपरिग्रहान् अहो भोजपते यूयं जन्मभाजो नृणामिह यत्पश्यथा सकृत्कृष्णं दुर्दर्शमपि योगिनाम् यद्विश्रुतिः श्रुतिनुतेदमलं पुनाति पादावने जनपयश्च वचश्च शास्त्रं भूःकालभर्जितभगापि यदङ्घ्रिपद्म परशोत्थशक्तिरभिवर्षति नोऽखिलार्थान् तद्दर्शनस्पर्शनानुपथप्रजल्प शय्यासनासनशयौनसपिण्डबन्धः येषां गृहे निरयवर्त्मनिवर्ततां वः स्वर्गापवर्गविरमः स्वयमास विष्णुः। श्रीशुक उवाच नन्दस्तत्र यदून् प्राप्तान् ज्ञात्वा कृष्णपुरोगमान् तत्रागमद्वृतो गोपैरनः स्थार्थैर्दिदृक्षया तं दृष्ट्वा वृष्णयो हृष्टास्तन्वः प्राणमिवोत्थिताः परिशस्वजिरे गाढं चिरदर्शनकातराः वसुदेवः परिष्वज्य सम्प्रीतः प्रेमविह्वलः स्मरन् कंसकृतान् क्लेशान् पुत्रन्यासं च गोकुले कृष्णरामौ परिष्वज्य पितरावभिवाद्य च न किञ्चनोचतुः प्रेम्णा साश्रुकण्ठौ कुरुद्वः तावात्मासनमारोप्य बाहुभ्यां परिरभ्य च यशोदा च महाभागा सुतौ विजहतुः शुचः रोहिणी देवकी चाथ परिष्वज्य व्रजेश्वरीं स्मरन्त्यौ तत्कृतां मैत्रीं बाष्पकण्ठ्यौ समूचतुः का विस्मरेत वां मैत्री मणिवृत्तां व्रजेश्वरी अवाप्याप्यैन्द्रमैश्वर्यं यस्या नेहप्रतिक्रिया एतावदृष्टपितरौ युवयोः स्म पित्रोः सम्प्रीणनाभ्युदयपोषणपालनानि प्राप्योषतुर्भवति पक्ष्मः यद्वदक्षिणोर्न्यस्तावकुत्र च भयौ न सतां परः स्वः। श्रीशुक उवाच गोप्यश्च कृष्णमुपलभ्य चिरादभीष्टं
यत् प्रेक्षणे दृशिषु पक्ष्मकृतं सपन्ति दृग्भिर्हृदि कृतमलं परिरभ्य सर्वास्तद्भावमापुरपि नित्ययुजां दुरापं भगवांस्तास्तथा भूता विविक्त उपसङ्गतः आश्लिष्यानामयं पृष्ट्वा प्रहसन्निदमब्रवीत् अपि स्मरथ नः सख्यः स्वानामर्थचिकीर्षया गतांश्चिरायितान् शत्रुपक्षक्षपणचेतसः अप्यवध्या यथास्मान् स्विदकृतज्ञा विशङ्कया नूनं भूतानि भगवान् युनक्ति वियुनक्ति च वायुर्यथा घनानीकं तृणं तूलं रजांसि च संयोज्याक्षिपते भूयस्तथा भूतानि भूतकृत् मयि भक्तिर्हि भूतानाममृतत्वाय कल्पते दिष्ट्या यदासीन्मत्स्नेहो भवतीनां मदापनः अहं हि सर्वभूतानामादिरन्तोऽन्तरं बहिः भौतिकानां यथाखं वार्भूर्वायुर्ज्योतिरङ्गनाः एवं हेतानि भूतानि भूतेष्वात्मात्मना ततः उभयं मय्यथ परे पश्यता भातमक्षरे श्रीशुक उवाच अध्यात्मशिक्षया गोप्य एवं कृष्णेन शिक्षिताः तदनुस्मरणध्वस्त जीवकोशास्तमध्यगन् आहुश्च तेन लीननाभपदारविन्दं योगेश्वरैर्हृदि विचिन्त्यमगाधबोधैः संसारकूपपतितोत्तरणावलम्बं गेहञ्जुषामपि मनस्युदीयात् सदा नः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे वृष्णिगोपसङ्गमो नाम 82तमोऽध्यायः।